देवदेवोत्तमदेवते सार्वभौम अखिलाण्डकोटिब्रह्माण्डनायक ऋषिगणवन्द्या सच्चिदानन्दात्मन् यजुर्वेदप्रिया यजुर्वेदसेवाम् अवधारय। श्रीगणेशाय नमः। ॐ श्री सरस्वत्यै नमः। ॐ श्री वेदपुरुषाय नमः। ॐ श्री गुरुभ्यो नमः। हरिः ॐ। हरिः ॐ। ॐ श्रीखण्डं चन्दनं दिव्यं श्रीखण्डं चन्दनं दिव्यं गन्धाढ्यं सुमनोहरं गन्धाढ्यं सुमनोहरं श्रीखण्डं चन्दनं दिव्यं गन्धाढ्यं सुमनोहरं श्रीखण्डं चन्दनं दिव्यं गन्धाढ्यं सुमनोहरं विलेपनं सुरश्रेष्ठ विलेपनं सुरश्रेष्ठ चन्दनं प्रतिगृह्यताम् चन्दनं प्रतिगृह्यताम् विलेपनं सुरश्रेष्ठ चन्दनं प्रतिगृह्यताम् विलेपनं सुरश्रेष्ठ चन्दनं प्रतिगृह्यताम् ॐ श्रीखण्डं चन्दनं दिव्यं गन्धाढ्यं सुमनोहरं विलेपनं सुरश्रेष्ठ चन्दनं प्रतिगृह्यताम् ॐ श्रीखण्डं चन्दनं दिव्यं गन्धाढ्यं सुमनोहरं विलेपनं सुरश्रेष्ठ चन्दनं प्रतिगृह्यताम् श्रीखण्डं चन्दनं दिव्यं गन्धाढ्यं सुमनोहरं विलेपनं सुरश्रेष्ठ चन्दनं प्रतिगृह्यताम् श्रीखण्डं चन्दनं दिव्यं गन्धाढ्यं सुमनोहरं विलेपनं सुरश्रेष्ठ चन्दनं प्रतिगृह्यताम् ॐ त्वां गन्धर्वाखनौस्त्वामिन्द्रस्त्वां बृहस्पतिः ॐ त्वां गन्धर्वाखनस्त्वामिन्द्रस्त्वां बृहस्पतिः त्वां गन्धर्वाखनौस्त्वामिन्द्रस्त्वां बृहस्पतिः ॐ त्वां गन्धर्वाखनस्त्वामिन्द्रस्त्वां बृहस्पतिः त्वामोखधे सोमो राजा विद्वान्यक्षमादमुच्यत त्वामोखधे सोमो राजा विद्वान् यक्षमादमुच्यत त्वामोखधे सोमो राजा विद्वान्यक्षमादमुच्यत त्वामोखधे सोमो राजा विद्वान् यक्षमादमुच्यत त्वामोखधे सोमो राजा विद्वान्यक्षमादमुच्यत त्वामोखधे सोमो राजा विद्वान्यक्षमादमुच्यत त्वां गन्धर्वाखनौस्त्वामिन्द्रस्त्वां बृहस्पतिः त्वामोखधे सोमो राजा विद्वान्यक्षमादमुच्यत त्वां गन्धर्वाखनौस्त्वामिन्द्रस्त्वां बृहस्पतिः त्वामोखधे सोमो राजा विद्वान्यक्षमादमुच्यत त्वां गन्धर्वाखनौस्त्वामिन्द्रस्त्वां बृहस्पतिः त्वामोखधे सोमो राजा विद्वान्यक्षमादमुच्यत। यहाँ पर ना नौ का थोड़ा अलग से उच्चारण हो रहा है कुछ। कहाँ पे? जैसे आखनौस्त्वा आ की मात्रा। हाँ आखनौस्त्वा नस्त्वा नहीं होगा ना अनुस्वार आ जाएगा ना नौस्त्वा
ॐ भूर्भुवः स्वः गणेशाम्बिकाभ्यां नमः गन्धं समर्पयामि। ॐ भूर्भुवः स्वः गणेशाम्बिकाभ्यां नमः गन्धं समर्पयामि। ॐ अक्षताश्च सुरश्रेष्ठाः ॐ अक्षताश्च सुरश्रेष्ठाः कुङ्कुमाक्ताः सुशोभिताः कुङ्कुमाक्ताः सुशोभिताः अक्षताश्च सुरश्रेष्ठाः कुङ्कुमाक्ताः सुशोभिताः अक्षताश्च सुरश्रेष्ठाः कुङ्कुमाक्ताः सुशोभिताः मया निवेदिता भक्त्या मया निवेदिता भक्त्या गृहाण परमेश्वर गृहाण परमेश्वर मया निवेदिता भक्त्या गृहाण परमेश्वर मया निवेदिता भक्त्या गृहाण परमेश्वर अक्षताश्च सुरश्रेष्ठाः कुङ्कुमाक्ताः सुशोभिताः मया निवेदिता भक्त्या गृहाण परमेश्वर अक्षताश्च सुरश्रेष्ठाः कुङ्कुमाक्ताः सुशोभिताः मया निवेदिता भक्त्या गृहाण परमेश्वर अक्षताश्च सुरश्रेष्ठाः कुङ्कुमाक्ताः सुशोभिताः मया निवेदिता भक्त्या गृहाण परमेश्वर अक्षताश्च सुरश्रेष्ठाः कुङ्कुमाक्ताः सुशोभिताः मया निवेदिता भक्त्या गृहाण परमेश्वर ॐ अक्षन्नमीमदन्तह्यवप्रिया अधूखत अक्षन्नमीमदन्तह्यवप्रिया अधूखत अक्षन्नमी ॐ अक्षन्नमीमदन्तः तह्यवप्रिया अधूखत तह्यवप्रिया अधूखत अक्षन्नमीमदन्तह्यवप्रिया अधूखत ॐ अक्षन्नमीमदन्तः नमी दीर्घ ॐ अक्षन्नमीमदन्तह्यवप्रिया अधूखत अक्षन्नमीमदन्तह्यवप्रिया अधूखत ॐ अक्षन्नमीमदन्तश्चवप्रिया अधूखत तह्यवप्रिया अधूखत तश्चवप्रिया अधूखत अक्षन्नमीमदन्तह्यवप्रिया अधूखत अक्षन्नमीमदन्तह्यवप्रिया अधूखत अक्षन्नमीमदन्तह्यवप्रिया अधूखत अस्तोखतस्वभानवो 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 विप्रानविष्ठायामति विप्रानविष्ठयामति विप्रानविष्ठायामति विप्रानविष्ठयामति जो जान्विन्द्रते हरि जो जान्विन्द्रते हरि अस्तोखतस्वभानवो विप्रानविष्ठायामति जो जान्विन्द्रते हरि अस्तोखतस्वभानवो विप्रानविष्ठयामति जो
जान्विन्द्र ते हरि अस्तोखतस्वाभानवो विप्रानविष्ठयामते जो जान्विन्द्र ते हरि अस्तोखतस्वाभानवो विप्रानविष्ठयामते जो जान्विन्द्र ते हरि अक्षन्नमे मदन्तः जवप्रिया अधोखत अस्तोखतस्वाभानवो विप्रा न विष्ठयामति जो जान्विन्द्र ते हरि अक्षन्नमे मदन्तः जवप्रिया अधोखत अस्तोखतस्वाभानवो विप्रानविष्ठयामति जो जान्विन्द्र ते हरि भूर्भुवः स्वः गणेशाम्बिकाभ्यां नमः अक्षतान् समर्पयामि ॐ भूर्भुवः स्वः गणेशाम्बिकाभ्यां नमः अक्षतान् समर्पयामि ॐ माल्यादीनि सुगन्धीनि ॐ माल्यादीनि सुगन्धीनि मालत्यादीनि वै प्रभो मालत्यादीनि वै प्रभु माल्यादीनि सुगन्धीनि मालत्यादीनि वै प्रभो माल्यादीनि सुगन्धीनि मालत्यादीनि वै प्रभु मया हृतानि पुष्पाणि मया हृतानि पुष्पाणि पूजार्थं प्रतिगृह्यताम् पूजार्थं प्रतिगृह्यताम् मया हृतानि पुष्पाणि पूजार्थं प्रतिगृह्यताम् मया हृतानि पुष्पाणि पूजार्थं प्रतिगृह्यताम् माल्यादीनि सुगन्धीनि मालत्यादीनि वै प्रभो मया हृतानि पुष्पाणि पूजार्थं प्रतिगृह्यताम् माल्यादीनि सुगन्धीनि मालत्यादीनि वै प्रभु मया हृतानि पुष्पाणि पूजार्थं प्रतिगृह्यताम् ॐ माल्यादीनि सुगन्धीनि मालत्यादीनि वै प्रभो मया हृतानि पुष्पाणि पूजार्थं प्रतिगृह्यताम् माल्यादीनि सुगन्धीनि मालत्यादीनि वै प्रभो मया हृतानि पुष्पाणि पूजार्थं प्रतिगृह्यताम् ॐ ओखाधीः प्रतिमोदध्वं पुष्पवतीः प्रसूवरीः ॐ ओखाधीः प्रतिमोदध्वं पुष्पवतीः प्रसूवरीः ओखाधीः प्रतिमोदध्वं पुष्पवतीः प्रसूवरीः ॐ ओखाधीः प्रतिमोदध्वं पुष्पवतीः प्रसूवरीः ओखाधीः प्रतिमोदध्वं पुष्पवतीः प्रसूवरीः ओखाधीः प्रतिमोदध्वं पुष्पवतीः प्रसूवरीः अश्वा इव सजितवरीर्विरुधाः पाराश्नवाः अश्वा इव सजितवरीर्विरुधः पाराश्नवः अश्वा इव सजितवरीर्विरुधाः पाराश्नवाः
अश्वा एव सजितवारिर्विरुधः पारायणवाः अश्वा एव सजितवारिर्विरुधाः पाराश्नवाः अश्वा एव सजितवारिर्विरुधः विरुधाः पाराश्नवाः पाराश्नवाः पारायणवाः पाराश्नवाः पारायणवाः अश्वा इव सजितवारिर्विरुधाः पाराश्नवाः अश्वा एव सजितवारिर्विरुधः पारायणवाः ॐ ओखधीः प्रतिमोदध्वं पुक्पवतीः प्रसोवरीः अश्वा इव सजितवारिर्विरुधाः पाराश्नवाः ओखधीः प्रतिमोदध्वं पुक्पवतीः प्रसोवरीः अश्वा इव सजितवारिर्विरुधाः पाराश्नवाः ॐ भूर्भुवः स्वः गणेशाम्बिकाभ्यां नमः पुष्पमालां समर्पयामि ॐ भूर्भुवः स्वः गणेशाम्बिकाभ्यां नमः पुष्पमालां समर्पयामि ॐ दूर्वाङ्कुरान् सुहरितान् अमृतान् मङ्गलप्रदान् ॐ दूर्वाङ्कुरान् सुहरितान् मृतान् मङ्गलप्रदान् दूर्वाङ्कुरान् सुहरितान् अमृतान् मङ्गलप्रदान् दूर्वाङ्कुरान् सुहरितान् मृतान् मङ्गलप्रदान् आनीतास्तव पूजार्थं आनीतास्तव पूजार्थं गृहाण गणनायक गृहाण गणनायक गृहाण गणनायक गृहाण गणनायक आनीतास्तव पूजार्थं गृहाण गणनायक आनीतास्तव पूजार्थं गृहाण गणनायक दूर्वाङ्कुरान् सुहरितान् अमृतान् मङ्गलप्रदान् आनीतास्तव पूजार्थं गृहाण गणनायक दूर्वाङ्कुरान् सुहरितान् मृतान् मङ्गलप्रदान् नमृतान् मङ्गलप्रदान् दूर्वाङ्कुरान् सुहरितान् मृतान् सुहरितान कर दो तो अमृतान हो जाएगा और अगर सुहरिता रखोगे नमृतान हो जाएगा। यदि अलग अलग करोगे तो नमृतान मंगलप्रदान दूर्वाङ्कुरान् सुहरितान् नमृतान् मङ्गलप्रदान् आनीतास्तव पूजार्थं गृहाण गणनायक आनीतास्तव पूजार्थं गृहाण गणनायक दूर्वाङ्कुरान् सुहरितान् अमृतान् मङ्गलप्रदान् आनीतास्तव पूजार्थं गृहाण गणनायक दूर्वाङ्कुरान् सुहरितान् अमृतान् मङ्गलप्रदान् आनीतास्तव पूजार्थं गृहाण गणनायक ॐ काण्डात् प्ररोहन्ति परुखः परुखस्परि ॐ काण्डात् प्ररोहन्ति परुखः परुखस्परि काण्डात् प्ररोहन्ति परुखः परुखस्परि ॐ काण्डात् प्ररोहन्ति परुखः परुखस्परि काण्डात् प्ररोहन्ति परुखः परुखस्परि काण्डात् प्ररोहन्ति परुखः परुखस्परि
एवानो दूर्वे प्रतनु सहस्रेण शतेन च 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 काण्डात् काण्डात् प्ररोहन्ति परुखाः परुखस्परि एवानो दूर्वे प्रतनु सहस्रेण शतेन च काण्डात् काण्डात् प्ररोहन्ति परुखाः परुखस्परि एवानो दूर्वे प्रतनु सहस्रेण शतेन च काण्डात् काण्डात् प्ररोहन्ति परुखाः परुखस्परि एवानो दूर्वे प्रतनु सहस्रेण शतेन च ॐ भूर्भुवः स्वः गणपतये नमः दूर्वाङ्कुरान् समर्पयामि ॐ भूर्भुवः स्वः गणपतये नमः दूर्वाङ्कुरान् समर्पयामि ॐ सिन्दूरं शोभनं रक्तम् ॐ सिन्दूरं शोभनं रक्तं सौभाग्यं सुखवर्धनं सौभाग्यं सुखवर्धनं सिन्दूरं शोभनं रक्तं सौभाग्यं सुखवर्धनं सिन्दूरं शोभनं रक्तं सौभाग्यं सुखवर्धनं शुभदं कामदं चैव सुखदं कामदं चैव सिन्दूरं प्रतिगृह्यताम् सिन्दूरं प्रतिगृह्यताम् सिन्दूरं प्रतिगृह्यताम् सिन्दूरं प्रतिगृह्यताम् शुभदं कामदं चैव सिन्दूरं प्रतिगृह्यताम् शुभदं कामदं चैव सिन्दूरं प्रतिगृह्यताम् सिन्दूरं शोभनं रक्तं सौभाग्यं सुखवर्धनं शुभदं कामदं चैव सिन्दूरं प्रतिगृह्यताम् सिन्दूरं शोभनं रक्तं सौभाग्यं सुखवर्धनं शुभदं कामदं चैव सिन्दूरं प्रतिगृह्यताम् ॐ सिन्धोरेव प्राध्वनेषु घनासोऽप्बातप्रमीयाः पतयन्ति जह्वाः ॐ सिन्धोरेव प्रादध्वनेषु घनासोऽप्बातप्रमीयाः पतयन्ति जह्वा सिन्धोरेव प्राध्वनेषु घनासोऽप्बातप्रमीयाः पतयन्ति जह्वाः ॐ सिन्धोरेव प्राध्वनेषु घनासोऽप्बातप्रमीयाः पतयन्ति जह्वाः सिन्धोरेव प्राध्वनेषु घनासोऽप्बातप्रमीयाः पतयन्ति जह्वाः ॐ सिन्धोरेव प्राध्वनेषु घनासोऽप्बातप्रमीयाः
प्रमीयः पतयन्ति जह्वाः सिन्धोरेव प्राध्वनेषु घनासो तप्रेम वातप्रमीयः पतयन्ति जह्वाः सिन्धोरेव प्राध्वनेषु घनासो वातप्रमीयः पतयन्ति जह्वाः सिन्धोरेव प्राध्वनेषु घनासो वातप्रमीयः पतयन्ति जह्वाः घृतस्य धारा अरुखो घृतस्य धारा अरुखो नब्बाजी काष्ठा नब्बाजी काष्ठा भिन्दन्नोर्मिभिः पिन्वमानः भिन्दनोर्मिभिः पिन्वमानः भिन्दन्नोर्मिभिः पिन्वमानः नूर्मिभिः भिन्दन्नोर्मिभिः पिन्वमानः घृतस्य धारा अरुखो नब्बाजी काष्ठा भिन्दन्नोर्मिभिः पिन्वमानः घृतस्य धारा अरुखो नब्बाजी काष्ठा भिन्दन्नोर्मिभिः पिन्वमानः पिन्वमानः और बोलो पिन्वमानः घृतस्य धारा अरुखो नब्बाजी काष्ठा भिन्दन्नोर्मिभिः पिन्वमानः घृतस्य धारा अरुखो नब्बाजी काष्ठा भिन्दन्नोर्मिभिः पिन्वमानः सिन्धोरेव प्राध्वनेषु घनासो वातप्रमीयः पतयन्ति जह्वाः घृतस्य धारा अरुखो नब्बाजी काष्ठा भिन्दन्नोर्मिभिः पिन्वमानः सिन्धोरेव प्राध्वनेषु घनासो वातप्रमीयः पतयन्ति जह्वाः घृतस्य धारा अरुखो नब्बाजी काष्ठा भिन्दन्नोर्मिभिः पिन्वमानः सिन्धोरेव प्राध्वनेषु घनासो वातप्रमीयः पतयन्ति जह्वाः घृतस्य धारा अरुखो नब्बाजी काष्ठा भिन्दन्नोर्मिभिः पिन्वमानः ॐ भूर्भुवः स्वः गौर्यै नमः सिन्दूरं समर्पयामि ॐ भूर्भुवः स्वः गौर्यै नमः सिन्दूरं समर्पयामि